अथ दशमोऽध्यायः। मेषराशेः भरणिनक्षत्रस्य तृतीयचरणम्। शिव उवाच एको वनिग्जनो देवी काकुत्स्थनगरे शुभे अग्निकोणे शिवपुरो योजनार्धप्रमाणके धनाढ्यो ह्यवसद्देवी वैश्यवृत्तिरतः सदा विक्रयं कुरुते देवी गुडम् अन्नं रसादिकम् एकस्मिन् समये देवी गुडमादाय चाध्वनि वृषभं भारसम्पन्नं करोति स्म वरानने भारेण पीडितो नड्वान् मृतः पति गतः शिवे न ज्ञातं तेन वै पापं वृषभाति समुद्भवम् एवं बहुतिथे काले बिल्वमङ्गलके पुरे वैश्यस्य मरणं जातं सरव्या सह भार्यया स्वर्गलोके गतो द्वौ च तौ च क्षेत्रप्रभावतः 60 वर्षसहस्राणि स्वर्गे भुक्तं शुभं फलम् ततः पुण्यक्षये जाते मर्त्यलोके वरानने अवन्तीनगरे जातौ धनधान्यसमन्वितौ मध्यदेशे विशालाक्षी पूर्वकर्मफलेन हि पुत्रो न जायते देवी गर्भपातस्तथा शिवे कन्यका वै प्रजायते पुनः पुनर्वरानने शरीरे च ज्वरोत्पत्तिः मध्ये मध्ये प्रजायते प्रायश्चित्तं प्रवक्ष्यामि पूर्वपापविशुद्धये सुवर्णस्य वृषं शुभ्रं फलपञ्चमितं तथा प्रतिमां कारये देवी वृषमेकं विभूषितं प्रपूज्य शिवमन्त्रेण वैदिकेन यथाविधि प्रदद्याद्विदुषे तस्मै ज्ञानिने शुद्धबुद्धये नमः शिवाय मन्त्रेण लक्षं जाप्यं प्रयत्नतः रोगतो मुच्यते देवी नात्र कार्या विचारणा इति दशमोऽध्यायः।